श्रीगुरुभ्यो नमः परमगुरुभ्यो नमः श्रीमदानन्दतीर्थभगवत्पादाचार्यगुरुभ्यो नमः वेदव्यासाय नमः भारत्यै नमः सरस्वत्यै नमः वायुवे नमः ब्रह्मणे नमः मातृभ्यो नमः पितृभ्यो नमः आचार्येभ्यो नमः हरिः ओम्। अथ श्रीसमुद्रविजये प्रथमः सर्गः। कान्ताय कल्याणगुणैकधाम्ने नवद्युनाथप्रतिमप्रभाय नारायणायाखिलकारणाय श्रीप्राणनाथाय नमस्करोमि। अनाकुलं गोकुलमुल्ललास यत्पानितं नित्यमनाविलात्मा तस्मै नमो नीरदनीलभासे कृष्णाय कृष्णारमणप्रियाय। अपि त्रिलोक्या बहिरुल्लसन्ति तमोहरन्ति मुहुरन्तरञ्च दिश्यादृशन्नो विशदाञ्जयन्ति मध्वस्य कीर्तिर्दिननाथदीप्तिम्। तमोनुदानन्दमवापलोकस्तत्त्वप्रदीकाकृतिको गणेन यदास्य शीतांशो वा गुरूंस्तान् श्रीविक्रमार्यान् प्रणमामि वर्यान्। मुकुन्दभक्त्यै गुरुभक्तिजायै सतां प्रसत्यै च निरन्तरायै गरीयसीं विश्वगुरोर्विशुद्धां वक्ष्यामि वायोरवतारलीलाम्। तामन्त्रवर्णैरनुवर्णनीयां सर्वेन्द्रपूर्वैरपि वक्तुकामे संक्षिप्तवाक्ये मयि मन्दबुद्धो सन्तो गुणाढ्या करुणां क्रियासुः। उच्चावचायेन समस्तचेष्टा किं तत्र चित्रं चरितं निवेद्यं किन्तुत्तमश्लोकशिखामणीनां मनोविशुद्ध्यै चरितानुवादः मालाकृतस्तश्चरिताख्यरत्नैरसूक्ष्मदृष्टेषु कुतूहलस्य पूर्वापरीकारमथा परं वा क्षम्यन्तु मे हन्तमोर्महान्तः। श्रीवल्लभाज्ञां ससुरेन्द्रयाज्ञां सम्भाव्य तमां त्रिलोक्यां प्राणेश्वरप्राणिगणप्रणेता गुरुस्वतां के शरणो गृहे भू। ये ये गुणानाम जगत्प्रसिद्धायन्तेषु तेषु स्म निदर्शयन्ति साक्षान्महाभागवतप्रवर्हं श्रीमन्तमेनं हनुमन्तमाहो। कर्माणि कुर्वन् परमाद्भुतानि सभासु दैवेषु सभाजितानि सुग्रीवमित्रं स जगत्पवित्रं रमापतिं रामतनुं ददर्श। पादारविन्दप्रणतो हरीन्द्रस्तदामक्तिवाभिन्नः अग्राहि पद्मोदरसुन्दराभ्यां दोभ्यां पुराणेन सबूरुषेण अदार्यशालावलिधारणेन व्यापादितेन्द्रप्रभवेन तेन प्राद्योतप्रीतिकृतानि कामम् अगद्विषा सन्दिदिशे सवीरः। कर्णान्तमानीय गुणग्रहित्रा रमेण मुक्तो रणकोविदेन स्वरन्नसौ वैरिभयङ्करो वोस्तक्षपादिप्रदरो यथाग्र्यः गोभिः सवानन्दितरूपसीतः स्वान्निर्दग्धपलाशिराशिः। अहो हनुमान्नववारिदोषो तृणाम्बुधेर्विष्णुपदेन नाम अपक्षपाती पुरुषस्त्रिलोक्याम् अभोगभोक्त्यः पतकादिराजन् विश्वम्भरं बिभ्रजसौजिगाय त्वरापराक्रान्तिषु चित्रमेतत् निवद्य सेतुं रघुवंशकेतुभ्रुवङ्गसम्भ्रान्तिपयोरिमध्ये मुष्टिप्रहारं दशकाय सीता सन्तर्जनग्रोत्तरमेशकोदात् ज्वज्जल्यमानो जलराघवाग्न्यो चक्रे सुग्रीवसुयाय जूके अध्वर्यवं युद्धमके प्रतिष्ठात्रा सुमित्रतनयेन साकम् रामार्जनेयो नयदप्रसूनं द्वाभ्यां कराभ्याम् अभवत् प्रयत्नः एकेन दोष्णानयरो गिरीन्द्रं सञ्जीवनाद्यश्रयमस्य नाभूत् सदारितारिं परमं पुमांसं समन्वयासीन्नरदेवपुत्र्यां वह्निप्रवेशादिगतात्म्यशुद्ध्या विराजितं काञ्चनमालयेव श्यामं स्मितास्यं मृदुदीर्घहस्तं सरोजनेत्रं गजराजयात्रं वपुर्जगन्मङ्गलमेशदृभ्याञ्जिरादयोध्याधिपते सुजेवे राज्याभिषेके वल्लेत्र सीता प्रेताय नस्तां भजतां दिशेति
रामस्य वाण्या मणिमञ्जुमाला व्याजेन दीर्घां करुणाबबन्ध हृदोरसौहार्दमृदादिमौलिन्यसेन हस्तेन दयार्जदृष्ट्या सेवाप्रसन्नो मृतकल्पवाचादिदेशदेवः सह भोगमस्मै पृष्टो न रामस्य बभूव तस्मान्न रामराज्ये सुलभं च किञ्चित् तत्पादसेवारतिरेशनैतत्तथा विभोगन्ननुसा विरक्तिः नमो नमो नाथ नमो नमस्ते नमो नमो राम नमो नमस्ते पुनः पुनस्ते चरणारविन्दं नमामि नाथेति नमन्सरे मे किं वर्णयामः परमं प्रसादं श्रीरापते तत्र हरिर्पवर्षे मुञ्चं नित्यनिषेवणार्थं स्वात्मानमेवैष ददौ यदस्मै स्वानन्दहेतो भजतां जनानां मग्नः सदा रामकथासुधायाम् रसाविधानीं च निजेवमानो रामं पतिं किं पुरुषे किलास्ते तस्यैव वायोरवतारमेनं सन्तो द्वितीयं प्रवदन्ति भीमम् सृष्टैवयं प्रीतिमता निलेना नरेन्द्रकान्ता सुषवेत्रकुन्ती इन्द्रायुधं हीन्द्रकराभिनुन्नं चिचेदपक्षान् क्षितिदारिणां प्राक् विभेदभूवृत्तुरसङ्गसङ्गाञ्चितं तपन्नो जननीकराग्र पुरे कुमारान् रसान् विहारान् निरीक्ष्य सर्वानपि मन्दलीलः कैशोरलीलां मतसिंहसङ्गां वने प्रवृत्तां स्मरतस्मिसूत्कान् भुक्तं च जीर्णं परिपन्तदत्तं विषं विषण्णो वृषवद्गुणोतः प्रमाणकोटे सहीलयागान्निदज्जगज्जीवनचित्रचित्रम् दग्ध्वा पुरं योगबलात् वीर्यं धर्मानिवांसान् सहजान् ददानः अदारिभावेन जगत्प्रभूज्यो योगीव नारायणमाससाद समर्प्यकृत्यानि कृते कृतानि व्यासाय भुम्ने सुकृतानि तावते करिष्यमाणानि च तस्य पूजां सङ्कल्पयामास सशुद्धबुद्धिः विष्णोपदक्षित्तकदन्निराशीक्षितान्यपक्षिप्रकरत्सु पक्षः ससोदरोथादितराजहंसः स राजहंसीमिव राजकन्याम् इन्दीवरश्रीजयसुन्दराभं स्थिराननिन्दुं दयितं मुकुन्दं स्वमातुलेयं कमलायताक्षं समभ्यनन्दित्सुचिराय भीमः महागतं चण्डरणं पृथिव्यां बर्हद्रतं मङ्क्षुनिरस्य वीरः राजानमद्युज्जलराजसूयं चकार गोविन्दसुरेन्द्रजाभ्यां दुःशासनेनाकुलितान् प्रियायः सूक्ष्मानराणान् नदिशान्तकेशान् जिगांसया वैरिजनस्य तीक्ष्णः सकृष्णसर्पानिव सञ्चकायान् ज्वाज्वल्यमानस्य वने वनेनं दिदक्ष्वार्तिवसातमुग्रं सत्त्वानि पुंसां भयदानि नाशं मृकोदराग्ने गुरुतेजसापुः भोगादिका भोगवतोरुणाख्यानि तस्य तस्सञ्चलतो धरेन्द्रे बहून् दिग्वान्मणिमत्पुरोगान्नसौ कटुन् क्रोधवशान् जगानान् अथैयशवेशान्तरभस्वलीनः क्रमेण वायुप्रभवस्वतेजाः रुद्धा किलाटं मुकरं प्रचण्डं भस्मे चकारा किल कीचकौघान् सकृष्णवत्नाविजयेन युक्तो मुहुर्महाहेतिधरो प्रदिश्य भीष्मद्विजहद्यैरतिभीषणामं विपक्षकक्षं क्षपयन् विरेजे करस्विनप्रोचलचानधीरान् निर्दग्धपक्षान् अतितीक्ष्णकोपान् सदार्थराष्ट्रान् बहुहेति लीलो विनाश्य विश्वान् रयाश्रियाभ कृष्णाङ्घ्रिपङ्केरुहभृङ्गराजः कृपकृष्णमुखम्भोरुहान्धराजः प्रजा सरोजावलिरश्मिराजः ससोदरो राजतवीरराजः पौत्रे पवित्रा चैमामि पौत्रे धरान्निदया सुरदीषु तापम् कीर्तिं त्रिलोक्यां हृदये मुकुन्दं विजयपदं संसारैः स भीमः विष्णोपदान्तं भजतानिलेन गुरप्रघातैरिति नाशितास्ते रसोज्जितास्त्यञ्जलवृत्तयोरं शोभानवेजुं सुरवैरिमेघाः एतत्प्रदीपं किल कर्तकामा नष्टौ च सङ्कटमेवमाप्य मुकुन्दवैगुण्यकथा स्वयोग्यां काले कलावा कलयन्त तेलम् यो भूरिवैरो मणिमान् व्रतप्राग्वाग्निपवोषवरुचोषितेशः सशङ्करङ्ग्रोगिजलेषु जज्ञे सृजा परेभ्य श्रियः सुरेन्द्राः सान्नायमौ यक्तवृदः कुभुक्वा शवापुरोढशमसरकामः मणिसृजं वा प्रवगो व्यवस्थो जग्राहवेदादिकमेशभावान् जनोन्नमेन्नापरतेति मत्वा षडच्चतुर्थाशमवेशबीजे पद्माकरं वा कुलशं जगीर्षो सुदद्गनो दुष्टगजो विशुद्धम् अवैदिकं माध्यमिकं निरस्तं निरीक्ष्य तत्तक्षसु पक्षपाति तमेव पक्षं प्रतिपादुकोऽसौ निरूपन्मार्गमिहानुरूपम् असत्पदेशं सदित्यक्तिं मायाख्यया संवृतिमभ्यदत्त ब्रह्महत्यखण्डं बत शून्यसिद्ध्यै प्रचन्नबोधो यमतः प्रसिद्धः
यद्ब्रह्मसूत्रोत्करभास्करं च प्रकाशयन्तं सकलं सगोभिः अचूचुरद्वेजसमूहवाहं ततो महातस्करमे नमाहुः स्वसूत्रजातस्य विरुद्धभाषी तद्वाक्यकारोऽमिति ब्रोन्यः तं तक्षणाद्यो नदिदिक्ततस्मात् सव्यासरूपो भगवान् क्षमभिः निगमसन्मणिदीपगणो भवत्तदुर्वाग्गणपङ्कनिगूढवाः अविदुषामिति शङ्करताकरः स किल शङ्कर इत्यभिशुश्रुवे विश्वं मिथ्या विवृगुणवान्नात्मनन्नस्ति भेदो दैत्या इत्थं व्यददत गिरां दिक्षु भूयप्रसिद्धम् आनन्दाद्यैर्गुरुगुणगणैः पूरितो वासुदेवो मन्दं मन्दं मनसि ददां मन्दनूनं तिरोभो इति श्रीमत्कविकुलतिलकत्रिविक्रमपण्डिताचार्यसुत नारायणपण्डिताचार्यविरचिते श्रीमत्सुमध्वविजये महाकाव्ये आनन्दाङ्के दुर्वादिमतव्याप्तिर्नाम प्रथमः सर्गः सम्पूर्णम् श्रीकृष्णार्पणमस्तु।